येनाक्षरसमाम्नाय मधुतम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रोत्रादन्तीचणैः पुण्यैः महर्षिणः तोष्टूयमनोज्ञ गुणोर्विद्यते। इदानीं वयं ह्यः उदुबधात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रं वयम् आरब्धवन्तः। उदुबधात् भावादिकर्मणोः अन्यतरस्याम् इति अस्ति तस्य सूत्रं। तत्र एतत् वयं पश्यतु। उदुबधात् भावादिकर्मणोः भावार्थे अनन्तरम् आदिकर्मणोः च इति तत्र विषयद्वये। तत्र उदुबधात् परा भावादिकर्मणोः सेण्निष्ठा वा कित् न स्यात् इत्युक्ते विकल्पेन अकिद्वद्भावः विधीयते। तत्र अनेन सूत्रेण किं भवति? उदुबधात् धातोः प्रभावे आदिकर्मणि च वर्तमानो निष्ठाप्रत्ययः सेट् अन्यतरस्यां न किद् भवति। तस्य आशयः एवमस्ति, विकल्पेन अकिद्वद्भावः भवति इति अतिदेशः क्रियते। अत्र अतिदेशसूत्रमस्ति, अतिदेशः क्रियते। अत्रापि विकल्पेन अकिद्वद्भावः विधीयते। कस्मात्? उदुबधात् उकारः उपधायां भवति तादृशधातु, उकारः उपधायां भवति तादृशधातु। तस्मात् भावार्थे अनन्तरं पुनः किमस्ति? आदिकर्मार्थे विहितः सेट् निष्ठा इट् सहित निष्ठा प्रत्ययस्य किं भवति? विकल्पेन कित् न भवति। विकल्पेन कित् न भवति इत्याशयः तस्य विकल्पेन अकित्वद्भावः भवति इति तस्य आशयः। विकल्पेन अकित्वद्भावः भवति अर्थात् कित् भवति चेदपि कित् रूपमपि भवति, कित् पुनः तस्य अकित्वद्भावः अपि भवति, अर्थात् कित् नास्ति इति भावः अपि भवति। अतिदेशः क्रियते। तावत्पर्यन्तं वयं ह्यः विवरणं कृतवन्तः। ततः अग्रे इदानीम् अस्माभिः गन्तव्यम् अस्ति। तत्र प्रथमम् उदाहरणमस्ति द्युतितं द्योतितम् इति उदाहरणद्वयम्। द्युतितम् इत्यपि उदाहरणमस्ति, द्योतितम् इत्यपि उदाहरणमस्ति। एवमेव मुदितं मोदितम् इति। तर्हि तत्र एकैकं वयं पश्यामः। तत्र द्युतितम् इति पश्यामः। द्युतितं द्योतितम् इति अस्ति। तत्र एवमस्ति, द्युतदीप्तौ इति धातुः अस्ति। द्युतदीप्तौ इति धातुः। द्युत इति अस्ति, द्युतदीप्तौ इति धातु तस्मात् आत्मनेपदी तत्र द्योतते, द्योतेते, द्योतन्ते इति सिद्धरूपं भवति। तत्र द्युत इति अस्ति। द्योतते, द्योतेते, द्योतन्ते इति तत्र सिद्धरूपे तथा वयं पश्यामः। तत्र पुनः द्युतधातोः तत्र अकारः इत् भवति, अकारः इत् भवति इति द्युत इति अवशिष्यते। द्युत इति तत्र अवशिष्यते। तत्र द्युत इति अवशिष्यते चेत् द्युत इति भवति। द्युत इति अस्ति तकारः एकक्षरम्। द्युत धातु तस्मात् तप् प्रत्ययः द्युत ता इति तिष्ठति। तस्मात् तदनन्तरं पुनः अग्रे किं भवति? द्युत ता इति स्थिते इडागमः भवति। इडागमः भवति चेत्
द्यु इति भवति द्युत अनन्तरम् इ अनन्तरं त इति द्युत इ त इति भवति। द्यु इति पश्यतु, तत्र धातोः वैशिष्ट्यं नाम, तत्र धातोः वैशिष्ट्यं नाम किं भवति? तत्र उकारः उपधा, उपधायां ह्रस्व उकारः अस्ति, उदुपथ अस्ति, उकारः अस्ति खलु, ह्रस्वः उकारः अत्र उपधायाम् अस्ति। द्यु इत्यत्र त उपधा उकारः, ह्रस्वः उकारः, उदुपथ धातुः अस्ति। उदुपथ धातुः अस्ति इति कृत्वा तत्र विकल्पेन अकित्वद्भावः भवति, अर्थात् कित् नास्ति, अकित्वद्भावः भवति। अकित्वद्भावः भवति चेत् तत्र किं भवति? एवं भवति, द्यो इति भवति, पुगन्तलघुपथस्य इति सूत्रेण गुणः भवति। पुगन्तलघुपथस्य इति सूत्रेण गुणे तत्र द्योत इत इति भवति, द्योत इत इति भवति, द्योत इत द्योतित इति भवति। तस्मात् सुप्रत्यय रुत्ते विसर्गे द्योतितः इति रूपं भवति, द्योतित इति रूपं भवति, एकं रूपं तत्। कित्वपक्षे इदानीम् अकित्वद्भावे एतदस्ति, कित्वपक्षे गुणः न भवति। कित्वपक्षे तु एवमेवं भवति, द्यु इति भवति, त भवति, अनन्तरम् इ त भवति, अकित्वद्भावः, तेन किं भवति? द्युतित इति भवति। तस्मात् सुप्रत्यय रुत्ते विसर्गे द्युतित इति रूपं भवति, द्युतितः इति रूपं भवति। अत्र क्षम्यताम्, अहं किञ्चित् तत्र नपुंसक पुल्लिङ्गे कृतवान्, वस्तुतः उदाहरणं तु नपुंसकलिङ्गे अस्ति, भावार्थक उदाहरणम् अस्ति। भावार्थक उदाहरणं द्युतितं, द्योतितं सुप्रत्ययः अमादेशे पूर्वरूपे द्योतितम् इति रूपं भवति तत्र इति तस्य विवरणमस्ति। तावदेव तत्र द्युतितम् इत्यस्य वक्तव्यमस्ति। तदनन्तरं पुनः अग्रिमम् उदाहरणं तत्र पश्यामः। अग्रिमम् उदाहरणमस्ति मुदितं मोदितम् इति अस्ति। मुदितं मोदितं साधुना इति अस्ति। मुदितं मोदितं साधुना आदिकर्मणः उदाहरणमस्ति एतत्। मुदितं साधुना मुदितम् आदिकर्मणः उदाहरणं, साधुना मुदितम् इति केचन साधुः अनन्तितः जातः जायमानः इत्यादि आदिकर्म। तर्हि अत्र अस्ति धातुः मुद धातु, मुदहर्षे इति धातुः अस्ति। मुदहर्षे इति धातोः एवं मोदते इति रूपं भवति आत्मनेपदी, भुवादिगणे अस्ति। भुवादिगणे आत्मनेपदी धातु मोदते मोतेते मोदन्ते मोदसे मोदेथे मोदध्वे मोदे मोदावहे मोदामहे इति सिद्धरूपं मुद धातु। मुद धातोः समान प्रक्रिया भवति, द्युत इव अत्रापि सर्वप्रक्रियाः भवति। मुद इटागमः तप्रत्ययः, पश्यतु तत्र तप्रत्ययस्य अकित्वद्भावः। अत्रापि वैशिष्ट्यं नाम उदुबध धातुः अस्ति, दकारात् पूर्वम् उकारः, उबधायाम् उकारः अस्ति, मुद धातु उदुपधः अस्ति, तेन कारणेन तत्र अकित्वद्भावः भवति, कित्तिव न भवति, अकित्वद्भावः। तर्हि मोद इति भवति, पुगन्तलघुपदस्य इति गुणे मोद इत इति भवति। तदनन्तरं पुनः मोदित इति भवति, सुप्रत्यये विसर्ग मोदित इति भवति, सुप्रत्यय अमादेशे पूर्वरूपे मोदितम् इति रूपं भवति। यदि अकित्वद्भावः न भवति, कित्वद्भावः भवति, कित्वत् भवति चेत् किं भवति? मुदितम् इति भवति, मुदितम् इति भवति। मुद इत मुदित, सुप्रत्यय अमादेशे पूर्वरूपे मुदितम् इति रूपं भवति। मुदितं साधुना इति रूपद्वयं, मुदितम् इत्यपि रूपमस्ति, मोदितम् इत्यपि रूपमस्ति। तदनन्तरं पुनः उपसर्गपूर्वकेपि एवमेवं भवति। प्रद्युतितः प्रद्योतितः साधुः इति अस्ति। तत्र भावार्थकः, अनन्तरं भावार्थक, यदा द्युतितम् इति भावार्थकम् आसीत्,
यदा द्युतितः प्रद्योतितः साधुः इति तत्र एवम् एतद् आदिकर्मणः उदाहरणमस्ति। प्रद्युतितः प्रद्योतितः साधुः इति आदिकर्मणः उदाहरणं। प्राउपसर्गपूर्वक द्युतिधातोः अपि प्रक्रिया भवति पूर्ववत् यथा प्रद्युतित इति। प्रमुदित प्रमोदित तथापि रूपमस्ति, साधुः अस्ति। प्रमुदितः प्रमोदितः साधुः इति प्राउपसर्गपूर्वक मुद धातु, तत्रापि अयं नियमः भवति, प्रक्रिया पूर्ववत् भवति। आदिकर्मणः उदाहरणम्, कर्मणः उदाहरणम्। प्रश्नः दलप्रयोजनम् उदुबधात् किम् इति प्रश्नः। अर्थात् किमर्थं सूत्रे उदुबधात् इति किमर्थम्? अत्र उदुबधात् इति किमर्थम् इति पृच्छति। उदाहरणं विदितम् इति प्रत्युदाहरणं दर्शितम्। विदितम् इति प्रत्युदाहरणं दर्शितं। तत्र विदितम् इत्यस्य किमस्ति? विद धातुः अस्ति। विद धातुः उदुबधा नास्ति। यदि उदुबधा इति न क्रियते तर्हि किं भवति स्म? इकार उपध धातोः अपि किं भवति स्म? अकिद्वद्भावः भवति स्म। तर्हि विदितं वेदितम् इति रूपद्वयं भवति स्म, परन्तु तद् अनिष्टमस्ति। विदितम् इत्येव रूपमस्ति, वेदितम् इति रूपं नास्ति। तस्मात् इदुपधस्य नास्ति, अथवा अन्य वर्णानां विषये तथा नास्ति। तेन कारणेन अत्र स्पष्टतया आचार्यः उदुबधात् इति, अन्यथा उदुबधं विहाय अन्येषामपि एवमेवं किं भवति? अकिद्वद्भावः भवति चेत् अत्र विद किं भवति स्म? वेद भवति स्म। तद् न भवेत् इति कृत्वा उदुबध इति विद इत्यादि धातूनां। तदेव तत्र उदुबधात् किम् इति विदितं। तर्हि विदितम् इत्यत्र किं भवति? विदितम् इत्यत्र विदितम् इति वि इट्टागमः एवं भवति, विदित इति रूपं भवति। विदितम् इति भवति। तत्र अयं नियमः नास्ति, अकिद्वद्भावः न भवति। कारणं सूत्रे उदुबधात् इति अस्ति इति कारणेन। अत्र उकारः उपधायां नास्ति, अत्र उपधायाम् इकारः अस्ति, तेन कारणेन तद् न भवति इति आशयः। तदनन्तरम् अग्रे गच्छामः वयम्। अग्रिमः विषयः तत्र भाव इत्यादि किम् इति प्रश्नः। भावादिकर्मणोः इति किमर्थम्? भावार्थे अथवा आदिकर्मणः इत्यर्थे वर्तमानकाले किमर्थम् इति प्रश्नः। तर्हि तत्र उक्तं रुचितं कार्षापणम् इति अस्ति। रुचितं कार्षापणम् इत्यत्र उदुपदात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रे भावादिकर्मणोः इत्यस्य प्रयोजनम् अस्ति। तत्र किमस्ति? अत्र कर्मार्थे रुचधातोः कर्मार्थे क्तप्रत्ययः आगतः अस्ति। कर्मणि क्तप्रत्ययः अस्ति। तत्र रुचितम् इत्यत्र रुचधातोः रुचितं कार्षापणम् इत्यत्र रुचधातोः किमस्ति? भावार्थे कर्मार्थे किमस्ति? कर्मार्थे क्तप्रत्ययः आगतः अस्ति। तर्हि तत्र अकिद्वद्भावः न भवेत्। धातुः अस्ति, किमस्ति? रुच धातुः अस्ति न, रुच धातु। अत्र उदुबध अस्ति, परन्तु किं नास्ति? अत्रत्य तप्रत्ययः किमस्ति? अत्रत्य तप्रत्ययः कस्मिन् अर्थे अस्ति? कर्म इति कर्मार्थे अस्ति। कर्मार्थे अस्ति चेत् अयं न भवति। अत्र एतस्य तु कुत्र भवति? एकं तु भावे भवति, अनन्तरं तु किं भवति? आदिकर्मणि भवति। उभयत्र भवति, आदिकर्मणि भवति, तत्रैव भवति, अन्यत्र न भवति इति दर्शयितुं तत्र एतत् उक्तम्। अत्र भावार्थे अस्ति इति कृत्वा आदिकर्मणि न
आदिकर्मणि न, तेन कारणेन अत्र किं नास्ति, अत्र अकित्वद्भावः न, अकित्वद्भावः न भवति। तावदेव तत्र वक्तव्यमस्ति। तदनन्तरं पुनः तत्र एवमस्ति, अग्रे वयं पश्यामः सेट् किम्, इट् सहित तप्रत्ययस्य इति किमर्थम्, इट् सहित तप्रत्ययस्य इति किमर्थम् इति प्रश्नः। तस्य उत्तरमस्ति इट् सहित इति अस्ति तत्र, सेट् किम्, तस्य उदाहरणमस्ति कृष्टम् इति उदाहरणं, तत्र प्रत्युदाहरणमस्ति सेट् किम् कृष्टम्। तत्र एकः धातुः अस्ति कृष धातुः, कृष तनूकर कृष कृ क अनन्तरं रु, राइट, कृ कृष धातु पश्यतु, कृष कृष आह्वाने, कृष आह्वाने इति धातु, क्रोशति इति भवति। तत्र कृष धातु अनिट् अस्ति, कृष धातु पश्यतु, कृष धातोः वैशिष्ट्यं नाम अनिट् अस्ति, इट् सहितं नास्ति। यदि सूत्रे सेट् इति न उक्तं तर्हि अनिट् धातूनां विषये अपि एवं भवति स्म। सेट् धातु, सेट् इति इट् सहित तप्रत्ययस्य, इट् सहित तप्रत्ययस्य एव भवति, यत् इट् रहित अनिट् न भवति। तर्हि तद् दर्शयितुमेव सूत्रे सेट् इति उक्तम्। अन्यथा कृष इत्यत्र क्रो इति भवति स्म, धातुः अस्ति कृ, कृष धातु, कृष धातु अस्ति, कृष धातोः इडागमः नास्ति, साक्षात् तप्रत्ययः भवति। पश्यतु, कृष धातोः तप्रत्ययः भवति, तत्र तप्रत्ययः भवति इति कृत्वा कृष इति तत्र तत्र इट् सहित कित् न भवति इति कृत्वा तत्र किं न भवति, अकित्वद्भावः न भवति। अर्थात् अत्र किमस्ति, उदुपध धातुः अस्ति, उदुपध धातुः अस्ति, अनन्तरं तस्मात् परे किमस्ति, तत्र तप्रत्ययः अपि अस्ति, परन्तु इट् सहित तप्रत्ययः नास्ति इति कृत्वा तत्र अकित्वद्भावः न भवेत् इति तत्र सेट् इति प्रयोजनं। कारणम् अत्र अनिट् अस्ति, अनिट् अस्ति चेत् अयं नियमः न फलति, अत्र न भवति। अत्र तदनन्तरं पुनः अग्रे एकं वार्तिकं, शप् विकरणेभ्य एव इष्यते इति एकं वार्तिकम्। शप् विकरणेभ्य एव इष्यते इति अस्ति, अर्थात् यत्र किमस्ति, शप् विकरण प्रत्ययेभ्यः एव तत्र अकित्वद्भावः भवति, अन्यत्र कित्वमेव भवति, अन्यत्र तु न भवति इति अस्ति। शप् विकरणम् इत्युक्ते कर्तरि शप् भुवादि प्रकरणे भुवादिगणे भवति, अन्यत्र तु न भवति। तत्र पश्यतु, यदा यदा उदाहरणाय प्रत्युदाहरणं ददाति, गुथितम् इति, गुध्यते इति अस्ति, गुथ धातुः अस्ति, गुथ परिवेष्टने इति अस्ति, तत्र दिवादि, दिवादिगणीयः धातुः। पश्यतु, सेट् अस्ति, गुध्यति, गुध्यतः गुध्यन्ति, गुध्यसि गुध्यतः गुध्यथ, गुध्यामि गुध्यावः गुध्यामः इति सिद्धरूपम्। गुथ धातु, तत्र किमस्ति, गुथ धातोः विषये दिवादिगणे अस्ति, शप् नास्ति, तत्र शप् विकरण प्रत्ययः नास्ति,
तत्र विकरणप्रत्ययः अस्ति दिवादिभ्यः श्यन् श्यन् इति विकरणप्रत्ययः भवति। श्यन् इति विकरणप्रत्ययः भवति चेत् तत्र पश्यतु गु ध इति धातु श्यन् विकरणप्रत्यय धातु अस्ति। अस्य तद् वैशिष्ट्यं तत्र धातु अस्ति दिवादिगणपठित धातु अस्ति। दिवादिगणपठित धातु अस्ति। धातोः गणः दिवादि दिवादि अस्ति। इडागमः अस्ति तप्रत्ययः भवति। पश्यतु दिवादिगणपठित धातु अस्ति। श्यन् विकरणं शप् विकरणं नास्ति। तर्हि अत्र पूर्वोक्तप्रकारेण सर्वलक्षणानि अत्र सन्ति। पश्यतु उदुबधा अस्ति। उदुबधा अस्ति। भावार्थे वा आदिकर्मार्थे भी वयं स्वीकर्तुं शक्नुमः, चिन्ता नास्ति। भावार्थं स्वीकरोतु। तर्हि भावार्थे अस्ति, उदुबधा अस्ति, सेट् अस्ति, तर्हि अकित्वत् भावः भवितुमर्हति, परन्तु न भवति। किमर्थम्? अयं नियमः शप् विकरणप्रत्ययः यत्र भवति तत्रैव भवति। शप् विकरणं कुत्र भवति? भुवादिगणे भवति। शप् विकरणं भुवादिगणे भवति। तेन कारणेन भुवादिगणं विहाय अन्यत्र अयं नियमः नास्ति। दिवादिगणे अयं धातुः गुध धातु दिवादिगणे अन्य सर्वलक्षणानि सन्ति। तथापि तत्र किं न भवति? तत्र किं न भवति? अकित्वद्भावः न भवति। तत्र साक्षात् गुधितम् इति रूपं भवति। गुध इत गुधित प्रत्ययमादेशे पूर्वरूपे गुधितम् इति रूपं भवति। इति तद् सम्पन्नम्। इदानीं सः विषयः। तस्मात् न इह न इह न इह इत्युक्ते अत्र अकित्वद्भावः न इत्यर्थः। इति तावत्पर्यन्तम् एतत् सूत्रम् उक्त्वा वयम् अग्रे गच्छामः। विवरणात्मकसूत्राणि सन्ति, अधिकसूत्राणि। तेन कारणेन महद्विवरणं करणीयं भवति। लघु लघु सूत्राणि न सन्ति। एकैकं सूत्रम् एकैकदिनं वक्तव्यं भवति। निष्ठायां सेटि इति अग्रिमं सूत्रम्। निष्ठायां सेटि तत्र एतत् सूत्रं कौमुद्यां पश्यामः। निष्ठायां सेटि निष्ठायां सेटि इति द्विपदं सूत्रम्। निष्ठायां सेटि इति द्विपदं सूत्रं। निष्ठायाम् इति सप्तमी एकवचनं, सेटि इति सप्तमी एकवचनम्। इटा सह वर्तते इति सेट्। इटा सह वर्तते इति सेट्। तस्मिन् इति सेटि। तस्मिन् इति सेटि। निष्ठायाम् इति सप्तम्यन्तम्। इट् सहित निष्ठासप्तक प्रत्यये परे किं भवति? तत्र किञ्चित् अनुवृत्ति अस्ति। नेः निच् प्रत्ययस्य नेः इति अनुवर्तते। नेरनिटि इति सूत्रात् नेः इति अनुवर्तते। नि इत्यस्य लोपः भवति। अतो लोपः इति सूत्रात् लोपः इति अनुवर्तते। न लोपः इति दत्तमस्ति, परन्तु तस्य आवश्यकता तु न दृश्यते। नेरनिटि इति सूत्रात् नेः इति अनुवर्तते। अतो लोपः इति सूत्रात् लोपः इति अनुवर्तते। तावत् पर्याप्तम्। पश्यतु निष्ठायां सेटि इट् सहित निष्ठा प्रत्यये परे नेः लोपः भवति। निच् प्रत्ययस्य लोपः भवति इति उक्तं। नि प्रत्ययस्य नि प्रत्ययः कः कदा भवति? नि प्रत्ययः भवति कस्मिन् अर्थे भवति? हेतु अर्थे, प्रेरणार्थे हेतुमति च इति सूत्रमस्ति। हेतुमति च इति सूत्रेण नि प्रत्ययः विधीयते। निच् प्रत्ययः विधीयते। प्रेरणार्थक प्रयोजकक्रिया दर्शयामि। हेतुमति च एतत् सूत्रमस्ति। हेतुमति च इति सूत्रमस्ति।
सूत्रद्वयमस्ति तत्र तस्मिन् विषये एतदपि सूत्रमस्ति सत्यापपाशरूप वीणातूल श्लोक सेना लोम त्वज वर्म वर्ण चूर्ण चुरादिभ्यो णिच्। तर्हि अत्र हेतुमतिच्छ इति सूत्रं। हेतुः स्वतंत्र कर्तुः प्रयोजकः तदीयः व्यापारः प्रेषणादिलक्षणो हेतुमान् तस्मिन् अभिधेये धातोः णिच् प्रत्ययः भवति। प्रेरक क्रिया प्रयोजक क्रिया इत्यर्थः। प्रयोजक व्यापारे प्रेषणादौ वाच्ये धातोः णिच् स्यात्। भवन्तं प्रेरयति भावयति इत्यादि तत्र प्रयोजक क्रिया इति भवन्तः जानन्ति। पठन्तं प्रेरयति इति पाठयति, कुर्वन्तं प्रेरयति इति कारयति, गच्छन्तं प्रेरयति इति गमयति। एतानि सर्वाणि रूपाणि निचन्त रूपाणि। प्रयोजक क्रिया प्रेरणार्थे णिच् भवति। प्रयोजक व्यापारे प्रेषणादौ वाच्ये धातोः णिच् स्यात् इति अर्थः। णिच् भवति धातुः। तादृश धातुः अस्ति निचन्त धातु इत्युच्यते। निचन्त धातु इत्युच्यते। यदा तत्र तादृश धातु यत्र प्रयुज्यते अर्थात् निचन्त धातोः प्रयोगे नेः लोपः स्यात्। कदा? सिट् सिट् अर्थात इट् सहित निष्ठा प्रत्यये परे किं भवति? णि प्रत्ययस्य लोपः भवति इति सूत्रार्थः। निर्लोपः स्यात् इति उक्तम्। निर्लोपः स्यात् इति उक्तम्। तत्र किं भवति इति पश्यामः। तेन किं? यदा उदाहरणं तत्र भू धातु भावितः इति अस्ति। भावितः इति अस्ति। भावितः इत्यत्र भूधातु अस्ति। भूधातु अस्ति। भूधातोः तत्र किं भवति? भूधातु भूसत्तायाम् इति णिच् प्रत्ययः भवति। एवं भवति। णिच् प्रत्ययः भवति। णिच् प्रत्ययः भवति चेत् भूधातोः णिच् प्रत्ययः भवति चेत् किं भवति? भू इ इति भवति। नकारस्य अनन्तरम् एतस्य लोपः भवति। णिच् प्रत्यये भवति परे णिच् प्रत्यये परे तत्र किं भवति? गुणः भवति। गुणः भवति चेत् भो नै णिच् अस्ति खलु, वृद्धि भवति। वृद्धि भवति चेत् भौ इति भवति। अचोन्यन् एवं भवति। ई भवति। तर्हि तत्र आवादेशः भवति। एवं पश्यतु। भावि इति धातुः भवति। एतत् निजन्तमस्ति। भूधातोः णिचि एवं तिष्ठति। भावि इति तिष्ठति। भावि इति तिष्ठति। तदेव भूधातोः भूसत्तायाम् इति सूत्रम् इति धातु। तस्मात् हेतुमति च इति सूत्रेण णिच् प्रत्ययः तस्य अन्य प्रक्रियाः भूत्वा भावि इति तिष्ठति। भावि इति तिष्ठति। तत्र किं भावि इति तिष्ठति चेत् तत्र पुनः भावि इति स्थिते तस्मात् पुनः तप्रत्ययः भवति। भावि इति भवति। अर्धधातुकस्य इड्वलादेः इति सूत्रेण पुनः इड आगमः। तर्हि इ अनन्तरं ता इति भवति। इदानीं सेट् अस्ति। निष्ठायां सेट् निष्ठा प्रत्ययः सेट् निष्ठा प्रत्ययः भवति। सेट् निष्ठा प्रत्ययः भवति चेत् किं भवति इत्युक्तं? णेः लोपः भवति। णि प्रत्ययस्य लोपः भवति। णिच् प्रत्ययस्य लोपः भवति। णिच् प्रत्ययस्य लोपः भवति चेत् किं भवति? भा व इति भवति। इता इति मिलित्वा
भावित इति रूपं भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे भावितः इति एकं रूपं, यदि कवतु प्रत्ययः भवति तर्हि भावित भावितवान् इति अपरं रूपं भवति। एवं भावितवान् इति रूपं भवति। इति तस्य विशेषतः। इदानीं स्पष्टम् अभवत् इति मन्ये। भूधातु, भूधातोः निच्छु भवति, हेतुमति च इति सूत्रं। हेतुमति च इति प्रयोजकक्रिया, प्रयोजकव्यापारं दर्शयति। भूनिच्छ भूयि भौ इ भावित इति भवति। तत्र भावितवान् इति रूपं भवति। तदनन्तरं पुनः अग्रे अग्रे किं प्रतिपादयति? तन्निष्ठाय भावितः भावितवान् इति श्वीदितः इति नेट् सम्प्रसारणम् इति उक्तं। तत्र किमस्ति? श्वी गतिवृद्धयोः इति धातु। श्वीदितो निष्ठायाम् इति सूत्रस्य स्मरणं कारयति। श्वीदितः इति, श्वीदितः इति किं दर्शयति आचार्यः? श्वीदितो निष्ठायाम् इति सूत्रं स्मारयति। अत्र पश्यतु, सूत्रमस्ति श्वीदितो निष्ठायाम्। तत्र श्व अनन्तरम् ईदित, एतयोः निष्ठायाम् इडागमः न भवति इति एकवारम् आचार्यः स्मारितवान्। श्वयतेः ईदितः ईदितः च निष्ठायाम् इडागमः न भवति इति अस्ति। श्वयतेर् ईदितश्च निष्ठायाम् इट् न इति उक्तं। निष्ठाप्रत्यये परे धातु अस्ति श्वी धातु। श्वी एषः धातुः अस्माभिः इतः पूर्वं दृष्टः अस्ति। गतिवृद्ध्योः इति श्वी धातु गतिवृद्ध्यो वृद्ध्योः इत्यर्थे श्वयति, श्वयतः, श्वयन्ति, श्वयसि, श्वयथः, श्वयथ इति उदाहरणं तत्र धातु। तस्मात् श्वी धातु, श्वी धातोः तप्रत्ययः निष्ठा इति सूत्रेण तप्रत्ययः। तदनन्तरं श्वीता इति स्थिते तत्र किं भवति? वचिस्वपि यजादीनां किति इति सूत्रं। वचिस्वपि यजादीनाम् इति सूत्रेण तत्र किं भवति? तत्र सम्प्रसारणं भवति। सम्प्रसारणं भवति चेत् तत्र कस्य सम्प्रसारणं भवति? वकारस्य सम्प्रसारणं भवति। वकारस्य सम्प्रसारणे किं किं भवति? श, एकक्षणं, श भिन्नं भिन्नं लिखामि। श इति भवति। अनन्तरं वि अस्ति, वि अस्ति। वकारस्य उ सम्प्रसारणं, तदनन्तरम् इकारः तत्र अस्ति, तदनन्तरं ता अस्ति। एवमस्ति। सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः। तेन किं भवति? श अनन्तरं किं पूर्वरूप एकादेशे उ अनन्तरं ता इति भवति। तर्हि शुत्त इति भवति। किं भवति? शुत्त इति भवति। शुत इति भवति चेत् तत्र किं भवति? हलः इति सूत्रेण, हलः इति सूत्रेण एतस्य दीर्घः भवति। कस्य? उकारस्य। उकारस्य। शू इति भवति। तदनन्तरं ता, एतदपि भवति हलः इति। तर्हि निष्ठातकारस्य नकारः भवति। वयं पूर्वं पठितवन्तः। किं सूत्रम्? ओदितश्च। ओदितश्च इति सूत्रेण निष्ठातकारस्य इदानीमेव पठितवन्तः वयं। शू तकारस्य स्थाने नकारः भवति। शूनः इति भवति। शूनः प्रत्ययरुक्ते विसर्गे शूनः इति रूपं भवति। शूनः इति तदेव सम्प्रसारणं
एतत् सर्वं तत्र आचार्यः स्मारयति। तत्र पश्यतु, श्वीतितः इति न इट् सम्प्रसारणं भवति, शूनः इति रूपं भवति, शूनः। अपरमस्ति दीप्तः इति एकम् उदाहरणमस्ति। दीप्तः, दीप्तः इत्यत्र कथं भवति? दीपी दीप्तौ इति धातु। किं धातु अस्ति? दीपी इति धातु। दीप्तौ इति मूलधातु दीपी इति अस्ति। मूलधातु एवमस्ति, दीपी दीप्तौ। दीप्यते दीप्यते दीप्यन्ते, दीप्यसे दीप्यते दीप्यध्वे, दीप्ये दीप्यावहे दीप्यामहे इति आत्मनेपदी दीप्तौ इति। तर्हि दीपधातु, दीपधातोः तप्रत्ययः। तत्रापि एवमेव दीपधातु, दीपधातु, तस्मात् पुनः किं भवति? तप्रत्ययः भवति दीपता। दीपता इति स्थिते किं भवति? ईदित् धातुः अस्ति, श्वीदितो निष्ठायाम् इति सूत्रेण इट् निषेधः भवति। इट् निषेधः भवति इति कृत्वा साक्षात् किं भवति? दीप्त इति भवति। सुप्रत्ययरुत्ते विसर्गे दीप्तः, दीप्तः इति भवति। तदनन्तरम् अपरमेकम् उदाहरणं दत्तमस्ति, गुहु धातु, गूढः। गुहु गूढः इति प्रयोगः। गुहु गूढः, सर्वधातूनां परिचयः बहु आवश्यकः भवति प्रयोगे। गुहु संवरणे इति धातु। गुहु संवरणे, गूहति, टू कवर, टू हाइड इत्यादि अर्थे। गूहति गूहतः गूहन्ति, गूहसि गूहतः इति। गूहते गूहेते गूहन्ते एवमपि रूपमस्ति। तत्र उभयपदी अस्ति खलु, उभयपदी धातुः अस्ति। गुहु संवरणे इति, गुहु संवरणे इति उभयपदी धातुः अस्ति। प्रक्रियां पश्यामः। गुह इति धातु, गुह इति तिष्ठति, गुह संवरणे इति। तत्र गुह संवरणे इति धातु बलादि आर्धधातुः अस्ति। इट् विकल्पेन भवितुम् अर्हति। अत्र गुह धातोः स्वरति सूति सूयति धूयूदितो वा इति सूत्रमस्ति। तेन सूत्रेण विकल्पेन इडागमः अत्र भवितुम् अर्हति। परन्तु अत्र किं भवति? तस्य निषेधः क्रियते। तत्र गुह अनन्तरं ता, गुह अनन्तरं ता इति स्थिते तत्र किं भवति? गुहता इति स्थिते इट् निषेधः। गुहता जशस्तदोर्धोर्थः इति सूत्रेण तत्र किं भवति? थकारादेशः भवति। न प्रथमं तु हकारस्य होठः इति सूत्रेण तत्र किं भवति? ठकारादेशः भवति। होठ, तत्र गु, तत्र किं भवति? ठकारादेशः। एवं भवति। गुढ इति भवति। होठः इति सूत्रं, होठः इति सूत्रेण एतत् भवति। तदनन्तरं पुनः किं भवति? चषस्तधूर्धूर्धः इति सूत्रेण तकारस्य किं भवति? थकारादेशः भवति। तर्हि किं भवति? गु, तदनन्तरं ठ, अनन्तरं अत्र किं भवति? तकारस्य स्थाने थकारादेशः भवति खलु। एवं भवति। ष्टुनाष्टुः, ष्टुनाष्टुः इति सूत्रेण किं भवति? ष्टुनाष्टुः इति किञ्चित् दीर्घप्रक्रिया अस्ति। ष्टुनाष्टुः इति सूत्रेण तत्र ढकारस्य स्थाने
कः आदेशः भवति ष्टुत्वं भवति ष्टुत्वं भवति चेत् एवं भवति तदनन्तरं पुनः किं भवति ष्टुनाष्टुः इति ठोठे लोपः इति सूत्रमस्ति ठोठे लोपः इति किं भवति प्रथमठकारस्य लोपः भवति ठो ठकारे परे ठकारस्य लोपः भवति ठोठे लोपः तर्हि गु अनन्तरं किं भवति ठ इति भवति इदानीं ठकाररेफयोः लोपः यत्र भवति तस्य पूर्वस्य स्वरस्य दीर्घः भवति इति नियमः ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रम् ढ्रलोपे पूर्वस्य दीर्घोणः सन्धिसूत्रमस्ति पूर्वं वयं पठितवन्तः इति मन्ये सूत्रमस्ति ढ्रलोपे पूर्वस्य दीर्घोणः इति तत्र अस्ति तेन किं भवति अत्र गु इत्यस्य स्थाने दीर्घः भवति तर्हि किं रूपं भवति गूढ इति भवति तस्मात् सुप्रत्यये रुक्ते विसर्गे गूढः इति प्रयोगः भवति गूढः इति प्रयोगः एवमस्ति प्रयोगः गूढः इति प्रयोगः तद् गुः इति धातोः निष्पन्नः शब्दः गूढः इति इतोपि किमपि उदाहरणमस्ति पश्यामः गुः गूढः वनु वतः तनु ततः इदानीं पश्यामः किं किम् अस्ति तत्र वनु वतः इति अस्ति वनु इति धातु वनु याचने इति धातु वनु याचने इति धातु तनादिगणे पठित धातुः अस्ति वनुते वन्वाते वन्वते वनुषे वन्वाधे वनुध्वे वन्वे वनुवहे वन्वहे वनुमहे वन्महे इति सिद्धरूपं भवति आत्मनेपदी सकर्मकधातु सेट् अत्र किं भवति अत्र वनुयाचने इति धातु तप्रत्यये वनुत्ता तत्र इट् विकल्पः भवति अत्रापि सेट् अस्ति चेदपि इट् विकल्पः भवति उदितश्च इति सूत्रेण उदितश्च इति सूत्रेण इट् विकल्पः भवति तर्हि तत्र एवं कथं वत वतः इति रूपं भवति वतः वन धातु अप्रत्ययः तत्र पूर्वप्रकारेण इडागमः भवितुम् अर्हति परन्तु तत्र इट् विकल्पः भवति पुनः इट् निषेधः भवति वन इत्यस्य नकारस्य वन इत्यस्य नकारस्य लोपः भवति नकारस्य लोपः भवति तत् कथं भवति इति पश्यामः एतत् सूत्रं पश्यतु अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रम् किं सूत्रमस्ति अनुदात्तोपदेश षष्ठाध्यायस्य चतुर्थपादस्य दीर्घं सूत्रम् अनुदात्तोपदेश वनति तनोति आदीनां किं भवति अनुनासिकलोपः भवति ये धातवः अनुनासिकान्ताः अनुदात्तोपदेशाः सन्ति तेषाम् अङ्कस्य वन इत्यस्य अङ्कस्य तथा तनोति इत्यादीनाम् अङ्कस्य झलादि कित् गित् प्रत्यये परे तत्र किं भवति लोपः भवति इति अत्र कित् प्रत्ययः परे अस्ति क्त प्रत्ययः कित् प्रत्ययः परे अस्ति वन इत्यस्य अनुनासिकस्य
अनेन सूत्रेण लोपः भवति। अनेन सूत्रेण लोपः भवति। एतत् सूत्रं नोट् कृत्वा स्थापयन्तु। यदा 6:4:37 अनुदात्तोपदेश वनतितनोत्यादीनाम् अनुनासिकलोपो किल छलि किङिति इति सूत्रं। तेन सूत्रेण किं भवति इत्युक्ते अत्र वन इत्यस्य नकारस्य लोपः भवति। नकारस्य लोपः भवति चेत् व त इति भवति। तस्मात् सुप्रत्यये रुत्ते विसर्गे वतः इति रूपं। वतः वन्याचने इति अस्ति। तनु ततः तनु इति वयं जानीमः। तनु धातु तनु विस्तारे। तनु धातु विस्तारे। तनु धातु कस्मिन् अर्थे अस्ति? विस्तारे अर्थे। तनु विस्तारे इति तनोति। तनु विस्तारे इति धातु। तनु विस्तारे इति धातोः कस्मिन् तत्र गणे अस्ति? तनादिगणे अस्ति। तनूतु तनुतात् तनुतां तन्वन्तु उभयपदी अस्ति। तनु तनुतात् तनुतं तनुता तनवानि तनुवाव तनुवाम तनुतात् तनुतां तनोति तनुतः तन्वन्ति इति अस्ति। तनोषि तनुतः तनुता तनोमि तनुवः तन्वः तनुमः तन्मः। आत्मनेपदी तनुते तन्वाते तन्वते इति रूपं भवति। तर्हि तत्र किमस्ति? तनु विस्तारे इति धातु। तत्रापि इट् विकल्पः। तत्र पुनः यस्य विभाषा इति लोपः निषेधः। तर्हि अत्रापि एवमेव समानविषयः। सर्वं समानमेव भवति। तत्र अनुदात्तोपदेश तत्सर्वं सूत्रम् अनुदात्तोपदेश वनति तनोति इत्यादीनाम् इति नकारस्य तत्र लोपः। तर्हि ततः इति रूपं भवति। ततः इति। ततः इति विस्तृतः इत्यर्थे ततः इति शब्दः भवति। ततः इति तप्रत्ययान्तः शब्दः। एकः धातुः अस्ति पत्ल पतने इति धातुः। पश्यतु, पत्ल गतौ इति धातुः अस्ति। धातु पत्ल पतने इति भवति। पत्ल धातुः अस्ति, गतौ इति अस्ति, परन्तु पतनार्थे अस्ति तत् धातुः प्रयोगः। पत्ल धातु वयं जानीमः पतति इति प्रयोगः भवति। पतति इति प्रयोगः। तर्हि तत्र एवमस्ति। पतेः सनि वेट्कत्वात् इडभावे प्राप्ते द्वितीयाश्रित इति सूत्रे निपातनात् इट्। पश्यतु अत्र पतेः सनि वेट्कत्वात् इडभावपक्षे इडभावे प्राप्ते द्वितीयाश्रित इति सूत्रे निपातनात् इट् इति किञ्चित् विवरणमस्ति। अल्पं विवरणम् अहं वदामि। तत्र सन् भवति। सन् प्रत्ययः तस्मात् धातोः पत् धातोः सन् भवति। प्रक्रियां पश्यामः। प्रक्रिया दर्शयामि। मूलधातुः अस्ति पत्। पत् इति धातु। पत् धातोः सन् प्रत्ययः भवति चेत् सनि इति उक्तं। पतेः सनि सन् प्रत्ययः भवति। सन् प्रत्ययः भवति चेत् तस्य इट् विकल्पेन भवति। तनि पति दरिद्राणाम् उपसंख्यानम् इति एकं वार्तिकमस्ति। तनि पति दरिद्राणाम् उपसंख्यानम् इति एकं वार्तिकमस्ति। तर्हि तेन वार्तिकेन तत्र किं भवति? तत्र विकल्पेन इट् भवति। तदनन्तरं यस्य विभाषा इति तत्र किं भवति? इट् निषेधः भवति। तर्हि पत् त इति भवति। पत् त इति स्थिते
वेट्क अस्ति, सन् प्रत्ययस्य लोपः भवति, पत् त इति भवति तप्रत्ययः। अत्र किं भवति, विकल्पेन इडागमः अस्ति। विकल्पेन इडागमः यत्र भवति तत्र तु वयं जानीमः यस्य विभाषा इति सूत्रेण तत्र इट् निषेधः भवति। इट् निषेधः भवति चेत् पतित इति रूपं कथं भवति? पत् धातोः तप्रत्ययान्ते पतित इति रूपमस्ति। पतित इति रूपमस्ति। पतित इति रूपं कथं प्राप्नोति? पतित इति रूपं प्राप्तुं न अर्हति। तेन कारणेन तत्र किं करोति, पतित इति सूत्रेण तत्र पतित इति इडागमः कर्तुं न शक्यते। तर्हि आचार्यस्य प्रयोगः प्रमाणं किं दर्शयति? तत्र पश्यतु, तत्र द्वितीयाश्रितातीत पतित इति सूत्रमस्ति। गत अत्यस्त प्राप्तापन्नैः इति सूत्रं समासे सूत्रमस्ति। किं सूत्रमस्ति? द्वितीया श्रितातीत पतित गत अत्यस्ता प्राप्तापन्नैः इति सूत्रं पश्यतु। अत्र आचार्यः स्वयमेव सूत्रे पतित इति प्रयोगं कृतवान्। सूत्रे कः प्रयोगः? पतित इति प्रयोगः आचार्येण कृतः। आचार्यप्रयोगः प्रमाणम्। आचार्यप्रयोगः प्रमाणं किं तथा प्रयोगः भवति इति। तेन किं ज्ञातव्यमस्ति? तत्र अस्माभिः एतत् ज्ञातव्यम्, इदानीं यस्य विभाषा इति सूत्रस्य अत्र यस्य विभाषा इति सूत्रेण लोपः भवति चेदपि पतित इति इट्युक्त पतित शब्दस्य पठनम् आचार्येण कृतवान् इति तत्र इट् निपातः कृतः इति अस्माभिः स्वीकर्तव्यम्। पतित इत्यत्र इट् निपातः कृतः आचार्येण। तर्हि तेन कारणेन अत्र किं रूपं भवति? पत्त इति रूपं न भवति, पतित इति रूपं भवति। तर्हि अत्र किं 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 ज्ञातव्यम् अस्माभिः? इट् इत्यस्य इटः आचार्यः इटः निपातनम् अत्र भवति। इटः निपातनम् इति अस्माभिः ज्ञातम्। पतित इत्यत्र इटः निपातनम् इति ज्ञातव्यम् अस्माभिः। इटः निपातनं कृतमस्ति अत्र। अन्यथा इडागमः भवितुं नार्हति। कारणं तत्र पूर्वमेव उक्तं मया, पत् इति तिष्ठति, तप्रत्ययः भवति, तस्य इट् विकल्पः भवति। यत्र इट् विकल्पः भवति तत्र यस्य विभाषा इति इट् निषेधः भवति। तर्हि इट्टेव नास्ति अत्र। तर्हि कथं पतित इति रूपम् इति प्रश्नः। तस्य उत्तरमेतत्। अत्र आचार्यस्य द्वितीयाश्रितातीतसूत्रमेव अत्र प्रमाणं पतित इत्यस्य प्रयोगस्य इति। एतत् सूत्रेण वयं तद् किञ्चित् साधयितुं शक्नुमः, पतित इति। इति एकः प्रकारः। द्वितीयः प्रकारः, कथं तत्र पतित इति प्रयोगस्य अपरमेकं साधूकरणं समन्वयमपि आचार्यः अग्रिमवाक्येन करोति। दीर्घं सूत्रमस्ति, अहम् आदौ एव उक्तवान्, किञ्चित् दीर्घमेव सूत्रमस्ति, विवरणम् अधिकमस्ति। से असिचि इति वेट्कत्वात् सिद्धे कृन्त इत्यादीनाम् ईतित्वेन अनित्यत्वात् ज्ञापनात् वा इति। अत्र यस्य विभाषा इति सूत्रस्य अनित्यतां स्थापयति। अर्थात् कुत्रचित् प्रवृत्ति भवति, कुत्रचित् प्रवृत्ति न भवति। अनित्यता इत्युक्ते किमस्ति? अनित्यता नाम कुत्रचित् प्रवृत्ति भवति, कुत्रचित् न भवति। कस्य सूत्रस्य? यस्य विभाषा इति सूत्रस्य अनित्यता इति विषयः। यस्य विभाषा इति सूत्रस्य अनित्यतां प्रतिपादयति आचार्यः। कथं वाक्यमस्ति इति पश्यामः। किं वदति इति? सेचि इति वेट्कत्वात् से असिचि इति एकं सूत्रम्।
से असिचि इति एकं सूत्रमस्ति 2506। सूत्रं पूर्णं पठतु। से असिचि कृत श्रुत श्रुत तृत नृतः इति सूत्रम्। सकारादौ असिचि आर्धधातुके कृत श्रुत श्रुत तृत नृत इत्येतेभ्यः धातुभ्यः वा इडागमः भवति इति एकं सूत्रम्। अत्र विषयः एवमस्ति, कृति छेदने इति धातु, श्रुति हिंसायाम् इति धातु, अनन्तरं नृति गात्रविक्षेपे इति धातु। एतेभ्यः किं भवति? श्वीदितो निष्ठायाम् इति सूत्रेण इट् निषेधः क्रियते। श्वीदितो निष्ठायाम् इति सूत्रेण इट् निषेधः क्रियते। एतत् धातुत्रयं कृति छेदने, श्रुति हिंसायाम्, अनन्तरं नृति गात्रविक्षेपे। सः इट् निषेधः एकप्रकारः इट् निषेधस्य श्वीदितो निष्ठायाम् इति एकः प्रकारः। अपरः प्रकारः अस्ति से असिचि कृत श्रुत श्रुत तृत नृतः इति सूत्रेण सकारादि प्रत्यये परे इट् विकल्पः भवति। एकक्षणम्। आम् एवं पश्यामि। एतद् एषः विषयः किञ्चित् दीर्घः विषयः अस्ति। मम एतस्य विवरणम् इतोपि अधिकं करणीयं भवति। तेन कारणेन अहम् इदानीम् एवम् अत्र इदानीं समयः अपि अल्पः अस्ति। एतं विषयं वयं सोमवासरे पश्यामः। दीर्घः विषयः, किञ्चित् इतोपि विवरणं करणीयमस्ति। तेन कारणेन एतं विषयं वयम् अग्रिमवर्गे वयं पश्यामः। अत्रैव अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् आघात् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।